ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः, भगवन्तः रसराजप्रभवः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः, तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन अद्य पुनरेकवारं वैशाखमासे शुक्लपक्षे दशम्यां बुधवासरे एतदनुसारं मे मासस्य सप्तमे दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सुविराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारम् अस्माभिः मङ्गलाचरणपूर्वकं एतस्याः यात्रायाः शुभारम्भः क्रियते। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। सद्गुरुं नत्वा वासनात्यागविधिः इत्यस्मिन् प्रकरणे भगवत्पादाः श्रीमच्छङ्कराचार्याः किं कथयन्ति तदस्माभिः ध्यानेन श्रोतव्यं वर्तते। अनात्मवासनाजालैस्थिरो भूतात्मवासना नित्यात्मनिष्ठया तेषां नाशे भाति स्वयं स्फुटा। यदा नाशः भवति तदा स्वयं स्फुटा भवति एवं च भाति। अत्र भाति इति क्रियापदं। यथा भातीदं सर्वलोकेषु गीयते नारदादिभिः वरिष्ठं सर्वशास्त्राणां तत्त्वं परमगोपितम्। अत्रापि भाति। तर्हि भाति अर्थात् शोभते, राजते, भ्राजते तद्वत्। किं तर्हि अत्र एतस्मिन् श्लोके
महत्वपूर्णं यत् कथनमस्ति तदस्ति नित्य आत्मनिष्ठया। यदि अस्माकम् आत्मनिष्ठा प्रतिदिनं भवति, नित्या अस्ति, सातत्यपूर्णा अस्ति, वेगेन प्रचाल्यमाना अस्ति, धारा प्रवाहेण प्रवहति, नितरां तिष्ठति, तादृशी यदि निष्ठा वर्तते, सा निष्ठा च यदि आत्मनि अस्ति चेत् भाति, स्वयं स्फुटा, स्वयं प्रकाशिता भवति। अस्माकं दायित्वम्, अस्माकं कार्यं केवलं निष्ठायाः वर्तते, किन्तु यदि सा निष्ठा अस्माभिः सम्यक् प्रकारेण परिपाल्यते चेत् स्वतः इदं कार्यं भवति। अत्र भगवत्पादाः कथयन्ति, यदा वासनानां पूर्णतया त्यागः भवति, पूर्णतया नाशः भवति, तस्मिन् समये आत्मतत्त्वं स्वयं प्रकाशितं भवति। अस्माभिः विचार्यते, यदि सम्यक् प्रकारेण आत्मतत्त्वं प्रकाश्यते, आत्मतत्त्वस्य प्रकाशः भवति चेत् वासनायाः त्यागः भविष्यति। किन्तु भगवत्पादाः कथयन्ति, वासनायाः त्यागः भविष्यति, आत्मनः प्रकाशः त्वया अनुभूयते, तदानीम् अनुभूतम् अनुभवं कर्तुम्, अनुभूतिं कर्तुं शक्यते। आत्मतत्त्वं स्वयं प्रकाशितमस्ति, आत्मा स्वयं प्रकाशितः वर्तते। आत्मा प्रकाशितः, आत्मतत्त्वं प्रकाशितं, स्वयं प्रकाशितमस्ति, किन्तु अत्र उक्तं नित्यात्मनिष्ठया। नित्यम् आत्मनि निष्ठा वर्तते चेत्, अर्थात ज्योतिषशास्त्रे यथा एकं वाक्यं वर्तते, किं कुर्वन्ति ग्रहाः सर्वे यस्य केन्द्रे बृहस्पतिः। जन्मकुण्डल्यां यदि केन्द्रस्थाने बृहस्पतिः अर्थात गुरुः भवति चेद् अन्ये ग्रहाः तस्य किमपि अशुभम् अहितं कर्तुं न प्रभवन्ति, न समर्थाः। यस्य केन्द्रस्थाने बृहस्पतिः अस्ति, तद्वत् यस्य मनुष्यस्य केन्द्रस्थाने आत्मतत्त्वम् अस्ति चेद् वासनारूपाः ग्रहाः तस्य किमपि अहितं कर्तुं न शक्नुवन्ति। तर्हि अत्र उक्तं नित्यात्मनिष्ठया। अस्माभिः भगवतः कृपाप्रसादेन प्रतिदिनं प्रातः आत्मतत्त्वविषये काचित् चर्चा क्रियते। तर्हि प्रातः एतस्मिन् समये तु अस्माकं केन्द्रस्थाने आत्मा एव भवति। पश्चात् शनैः शनैः यथा दिवसवृद्धिर्भवति तथा तथा व्यवहारस्य प्राधान्यता भवति, दैनिकव्यवहारस्य प्राधान्यता भवति। कदाचित् शरीरं दृष्ट्वा, कदाचित् परिवारं दृष्ट्वा, कदाचित् समाजं दृष्ट्वा अस्माभिः व्यवहारः क्रियते। किन्तु अनेन सत्रेण अयम् एकः महान् लाभः वर्तते, यत् भगवत्पादाः प्रतिदिनम् आत्मतत्त्वविषयकं किमपि स्मारयन्ति। तर्हि अत्र आत्मनिष्ठा वर्तते। यथा एका भक्तिनिष्ठा भवति, यथा एका ज्ञाननिष्ठा भवति, यथा एका कर्मनिष्ठा भवति, तद्वदत्र भगवत्पादाः कथयन्ति एका आत्मनिष्ठा वर्तते। किन्तु अत्र सातत्यम् आवश्यकं, नैरन्तर्येण भवति। चिन्तनं भवति किन्तु नैरन्तर्येण भवति। तैलधारया यथा तैलस्य धारा नैरन्तर्येण पतति चेत् तत् पात्रपूर्णं भवति। तर्हि कर्मनिष्ठा तदाग्नेया यदा चित्तं प्रसीदति,
ज्ञाननिष्ठा तदा ज्ञेया यदा सर्वज्ञता भवेत्, भक्तिनिष्ठा तदा ज्ञेया यदा कृष्णः प्रसीदति इति आचार्यचरणानां यद्वचनं वर्तते तदनुसन्धाने अत्र भगवत्पादाः कथयन्ति तद्वदेका निष्ठा वर्तते आत्मनिष्ठा। अहं मयि स्निह्यामि, अस्माकं निष्ठा भवति कदाचित् शास्त्रे, कदाचित् मातरि, कदाचित् पितरि, कदाचित् संबंधे, कदाचित् समाजे, कदाचित् व्यवहारे, कदाचित् कुटुंबे, कदाचित् परिवारे। किन्तु यथा एतेषु स्थानेषु अस्माकं निष्ठा भवति, अस्माकं समर्पणं भवति, अस्माकं शरणागतिः भवति, अस्माकं प्रपन्नता भवति, तद्वत् भगवत्पादाः कथयन्ति यदि तादृशीरेव प्रपन्नता, तादृशीरेव शरणागतिः, तादृशीरेव निष्ठा यदि तव त्वयि अस्ति चेत् भाति स्वयं स्फुटा, पश्चात् स्वयं प्रकाशः भवति। प्रकाशः करणीयः न भवति अपितु भवति। बाह्यजगति यदा सूर्यस्य उदयः भवति चेत् सर्वत्र प्रकाशः भवति, किन्तु आत्मा अपि एतस्य शरीररूपस्य जगतः आत्मा वर्तते। किन्तु अयम् आत्मा न केवलं दिवसे एव प्रकाशितः भवति, अयं सूर्यः न केवलं दिवसे एव प्रकाशितः भवति अपितु रात्रौ अपि प्रकाशितः भवति। अहर्निशं प्रकाशते। यथा अहर्निशं सेवामहे अस्ति तद्वद् अहर्निशं प्रकाशते। आत्मतत्त्वे यदि अस्माकं निष्ठा वर्तते चेत् प्रकाशः सदा सर्वदा वर्तते, अहर्निशं वर्तते, दिवारात्रौ वर्तते। तर्हि यथा कर्मनिष्ठा, यथा ज्ञाननिष्ठा, यथा भक्तिनिष्ठा तद्वदत्र आत्मनिष्ठा। अहं मयि स्निह्यामि, मम केन्द्रस्थाने मम आत्मा अस्ति। यस्य केन्द्रस्थाने तस्य आत्मा अस्ति, अन्ये सर्वेपि ग्रहाः अर्थात् अन्यानि इन्द्रियाणि तस्य किमपि अहितं कर्तुं न प्रभवन्ति। केन्द्रस्थाने आत्मा अस्ति इति कृत्वा इति अत्र भगवत्पादैः निरूपितम्। ततश्च अग्रे भगवत्पादाः कथयन्ति, सावधानेन अस्माभिः श्रोतव्यम्। यथा यथा प्रत्यगवस्थितं मनस्तथा तथा मुञ्चति बाह्यवासनाः, निःशेषमोक्षे सति वासनानामात्मानुभूतिः प्रतिबन्धशून्या। एवं प्रकारेण पद्यं वर्तते। आदौ पदच्छेदः। यथा यथा प्रत्यग अवस्थितं मनः तथा तथा मुञ्चति बाह्यवासनाः, निःशेषमोक्षे सति वासनानाम् आत्मानुभूतिः प्रतिबन्धशून्या इति पदच्छेदः। अत्र यथा यथा एवं च तथा तथा यत्तदोर्नित्यसम्बन्धः। यत्र यकारः भवति तत्र तकारः भवति एव। तर्हि यत्तदोर्नित्यसम्बन्धः यदि सख्यं कर्तव्यमस्ति चेत् यथा यकारतकारयोः वर्तते तथा सख्यं कर्तव्यं। यदा यदा तदा तदा, यथा यथा तथा तथा, यादृशः तादृशः, यस्य तस्य, एवं प्रकारेण भवति। यथा यथा हि पुरुषः कल्याणे कुरुते मनः तथा तथास्य सर्वेऽर्थाः सिद्ध्यन्ते नात्र संशयः। एवमपि एकः श्लोकः अस्ति यस्य अनुसन्धानं, यस्य सम्बन्धः अनेन श्लोकेन सह कर्तुं शक्यते। यथा यथा मनुष्यः कल्याणे मनः कुरुते तथा तथा तस्य सर्वेपि अर्थाः सिद्ध्यन्ते, अत्र संशयः नास्ति। एतस्मिन् श्लोके अपि भगवत्पादैः उक्तं यथा यथा। किं यथा यथा?
तर्हि उक्तं यथा यथा प्रत्यग् अवस्थितं मनः, प्रत्यग् अवस्थितं मनः अर्थात् अंतरात्मनि अस्माकं मनः प्रतिष्ठितं भवति। यथा मनः बाह्यजगति परिभ्रमति तदेव मनः यदि आभ्यन्तरजगति आत्मनि स्थिरं भवति तर्हि तथा तथा मुञ्चति बाह्यवासनाः। मनसि वासनाः सन्ति किन्तु बाह्यजगति यदि मनः धावति, बाह्यजगति यदि मनः भ्रमति चेदेव, किन्तु तदेव मनः यदि आभ्यन्तरजगति आत्मनि यदि स्थिरं भवति चेत् तथा तथा मुञ्चति बाह्यवासनाः। पश्चात् तस्य प्रवृत्तिः बाह्यजगति न भवति, आभ्यन्तरजगति भवति। सः आत्मा रामो भवति, आत्मनि एव रममाणो भवति। अतः सर्वादौ किं कर्तव्यं? तर्हि यदस्माकं मनः बाह्यपरिभ्रमणाय गच्छति अस्माभिः प्रयत्नपूर्वकं तन्मनः पुनः आत्मनि स्थापनीयम्। भगवान श्री कृष्ण भगवद्गीतायामपि कथयति यथा यथा हि पुरुषः तद्वत् यतो यतो निश्चरति मनः चञ्चलमस्थिरम्। इदं मनः चञ्चलमस्ति, यत्र यत्र गच्छति अस्माभिः अधिकं किमपि न कर्तव्यं, यत्र यत्र गच्छति तत्र तत्र अस्माभिरपि गन्तव्यं, केवलं द्रष्टव्यं साक्षिभावेन यद् मनः कुत्र गच्छति। अस्माकं दुःखं कष्टं च किं वर्तते? तर्हि मनः गच्छति चेद् वयं प्रेषयामः, भवतु यत्र कुत्रापि त्वया भ्रमणं कर्तव्यमस्ति कुरु। किन्तु अत्र भगवान् कथयति भगवद्गीतायां यतो यतो निश्चरति मनः चञ्चलमस्थिरम्। यत्र यत्र अस्माकं मनः चञ्चलं परिभ्रमति तस्य तस्य पृष्ठे अस्माभिः गन्तव्यं, येन मनः जानीयात् यद् मम स्वामी मम पृष्ठे एव वर्तते, सः पश्यति। यथा एकः बालः अस्ति, बालकः अस्ति, बहु चञ्चलः अस्ति। यदि सः चञ्चलः बालः किं करोति? तर्हि चाञ्चल्यं दर्शयति, चाञ्चल्यं दर्शयति। तर्हि तस्य बालकस्य माता यदि गृहे यत्र यत्र बालकः परिभ्रमति तस्य तस्य बालकस्य पृष्ठे तस्य माता भवति चेत् सः बालकः जानाति मम माता मां पश्यति। अहं यत्किमपि वस्तु गृहीत्वा यथा तथा यत्किमपि कर्तुं न शक्नोमि। यदि मातुः ध्यानं नास्ति, यदि पितुः ध्यानं नास्ति, यदि गृहे न कोऽपि पश्यति चेत् सः बालकः किं करोति? यत् कर्तुम् इच्छति तत् करोति, तत्र उपद्रवः भवति। बालकः उपद्रवं करोति, वस्तूनि त्रोटयति बालकः। किमर्थं? बालकस्य उपरि कस्यापि ध्यानं नास्ति इति कृत्वा। किन्तु बालकः उपद्रवं कर्तुम् इच्छति, किन्तु यदि बालकः जानाति यद् मम माता मां पश्यति, मम पिता मां पश्यति चेत् बालकः किमपि कर्तुं न शक्नोति। कारणं सः जानाति यदि अहं तथापि किमपि करिष्यामि चेत् ताडयिष्यति, मारयिष्यति, प्रहारं प्रहरिष्यति। तद्वत् अस्माकं मनः यत्र यत्र गच्छति तस्य तस्य पृष्ठे अस्माभिः गम्यते चेत् पश्चात् मनः अन्यत्र परिभ्रमणं कर्तुं न शक्नोति। कारणं सः तन्मनः जानाति, तन्मनः जानाति यद् मम स्वामी यद् आत्मतत्त्वमस्ति, यः आत्मा अस्ति स मम पृष्ठे एव वर्तते, मम क्रियां पश्यति। पश्चात् यथा यथा प्रत्यग् अवस्थितं मनः तथा तथा बाह्यवासना अर्थात बाह्य जगति एव वासना वर्तते। यदि अस्माभिः नेत्रे निमील्य उपविशामः वयं चेत् वासनायाः प्रश्नः नास्ति इति कृत्वा पुराकाले सर्वेपि ऋषयः मुनयः
वने तिष्ठन्ति स्म तथापि नेत्रे निमील्ये उपविशन्ति स्म। कारणं नेत्राभ्याम् अस्माभिः यद् द्रष्टव्यमस्ति तद् वयं न पश्यामः चेत् बाधा भवति। एवं नेत्रयोः कारणेन मनः बहिः परिभ्रमति, श्रोत्रयोः कारणेन मनः बहिः परिभ्रमति। कुतश्चित् ध्वनिः आगच्छति, उत्तमः ध्वनिः आगच्छति, चलचित्रस्य गीतं चलति, कर्णः तत्र गच्छति, श्रवणेन्द्रियं तत्र गच्छति वा कर्णौ तत्र गच्छतः। तद्वत् भवतु परमात्मना यत् सृष्टं तत् जगत् बहु उत्तमं वर्तते। कारणम् ईश्वरस्य रचना कदापि सामान्या न भवति। यदि अस्माभिः समुद्रतटं गम्यते चेत् निश्चयेन समुद्रस्य अवलोकनं दर्शनं कर्तव्यं भवति। कारणं समुद्रः परमात्मनः उत्तमा रचना अस्ति। अतः समुद्रः अस्माभिः द्रष्टव्यः। वनं गम्यते, उपवनं गम्यते, उद्यानं गम्यते, यत्र कुत्रचिदपि अस्माभिः गम्यते तत्र प्रकृतिः वर्तते, परमात्मनः सर्जनम् अस्ति, तदस्माभिः द्रष्टव्यं। किन्तु समाजे संसारे जनानाम् आवागमनं, व्यवहारः, क्रिया प्रतिक्रिया एतत् सर्वं यत् चलति तत्र तत्र यदि अस्माभिः दृष्टिपातः क्रियते चेत् वासना वृद्धिः भवति। कः अस्ति, का अस्ति, कुत्र गच्छति, केन सह गच्छति, किमर्थं गच्छति, कदा गमिष्यति, एवं प्रकारेण यदि अवलोकनं क्रियते, अनेन कारणेन यदि अस्माकं मनः बहिः परिभ्रमति चेत् वासना त्यागः न भवति, वासना वृद्धिर्भवति। प्रपञ्चः न कर्तव्यः। कोऽस्ति, कस्य अस्ति, कदा आगतः, कदा गमिष्यति। तर्हि भगवत्पादाः कथयन्ति तव इदं कार्यं नास्ति, त्वया इदं न चिन्तनीयं। त्वया तु तत् चिन्तनीयमस्ति कस्त्वं, कोऽहं, कुत आयातः, का मे जननी, को मे तातः। तर्हि जगतः पितरौ वन्दे पार्वती परमेश्वरौ। का मे जननी, को मे तातः इत्यत्र अस्माकं या अस्माकं जननी अस्ति, जनयित्री अस्ति, माता अस्ति, यस्याः गर्भेण अस्माकं जन्म जातं, सा अस्माकम् आदिमाता नास्ति। अस्माकम् आदिमाता, अस्माकम् आदिपिता तु जगतः पितरौ वन्दे पार्वती परमेश्वरौ। तर्हि अत्र भगवत्पादाः पुनः कथयन्ति यथा यथा प्रत्यग् अवस्थितं मनः अर्थात् बाह्यजगति परिभ्रमणं करोति, यात्रां करोति, विहारं करोति चेत् वासनात्यागः न भवति। किन्तु यदि मनः आत्मनि स्थिरं भवति, नेत्रे निमील्ये यदि अस्माभिः स्थीयते, नान्यथा वने उपवने तु किं भवति? खगाः भवन्ति, तेषां मधुरः कलरवः चलति, वृक्षाः भवन्ति, पशवः भवन्ति। तेषाम् अवलोकनेन किं भवति? तथापि ऋषिभिः मुनिभिः तत्र वने उपवने स्थित्वा वृक्षाणां, नदीनां, पर्वतानां, पशूनां, पक्षिणाम् अवलोकनं न कृतं, तथापि तत्र ते ध्याने उपविष्टाः। तेन कारणेन वासनात्यागः जातः इति कृत्वा अत्र भगवत्पादाः कथयन्ति तथा तथा मुञ्चति बाह्यवासनाः। मुञ्चति, त्यजति। न जारजातस्य ललाटशृङ्गं, कूलप्रसूतेन च पाणिपद्मं, यदा यदा मुञ्चति वाक्यबाणं, तदा तदा जाति कुलप्रमाणम्। मनुष्यः केन प्रकारेण वदति, व्यवहरति, तेनाधारेण निर्णयः भवति यदि एतस्य कुलं कीदृशं वर्तते, एतस्य परिवारः कीदृशः वर्तते, एतस्य सम्पर्कः कीदृशः वर्तते, कीदृशैः जनैः सह एतस्य सम्बन्धः अस्ति, एवं प्रकारेण तत्र प्रोक्तं वर्तते।
तर्हि मनुष्यस्य भाषणेन, मनुष्यस्य भाषाप्रयोगेण जातिकुलप्रमाणं भवति। तद्वत् यदा यदा मुञ्चति वाक्यबाणम्, अर्थात यदा यदा मुखात् किमपि निस्सरति, निर्गच्छति, वदति, तदा तदा जातिकुलप्रमाणं भवति। तद्वदत्र उक्तं मुञ्चति बाह्यवासनाः। यदि मनः आत्मनि स्थिरं भवति चेत् बाह्यवासनाः मनः मुञ्चति, त्यजति। एवं प्रकारेण उक्तं निःशेषमोक्षे सति वासनानाम् आत्मानुभूतिः प्रतिबन्धशून्या। वासना त्याग विधौ अयम् अन्तिमः श्लोकः वर्तते। इदं प्रकरणम् अत्र पूर्णं भवति। अतः वासना त्याग विधौ अस्माभिः किं कर्तव्यम्, अस्माकं किं दायित्वं, तर्हि अनेन श्लोकेन भगवत्पादाः इदं प्रकरणम् उपसंहरन्ति। अर्थात् अत्र उपसंहारः वर्तते एतस्य प्रकरणस्य। पुनरेकवारं भगवत्पादाः कथयन्ति, यदि न्यूनाः वासनाः सन्ति, स्वल्पातिस्वल्पमात्रायां यदि वासनाः सन्ति चेत् मनः विक्षिप्तं न भवति। मनसि बह्व्यः इच्छाः सन्ति, बहवः मनोरथाः सन्ति चेद् वासना वृद्धिर्भवति। अत्र वासना वृद्धिर् अर्थात् अस्माभिः वासना शब्दस्य प्रयोगः बहु निम्नकक्षायां क्रियते, किन्तु तथा नास्ति। इच्छानाम् आलयः, इच्छालयः अर्थात् वासना। इच्छा तु एका एव कर्तव्या वर्तते। व्याकरणशास्त्रे अपि उक्तं वर्तते, पौराणिकग्रन्थेषु अपि उक्तं वर्तते। एका एव इच्छा, मोक्षे इच्छा, मोक्षे धीः इति एका एव इच्छा। केचन कथयन्ति मोक्षस्य इच्छा न कर्तव्या, मोक्षस्यापि इच्छा न कर्तव्या। न मोक्षस्याकाङ्क्षा भव विभववाञ्छापि च न मे उक्तं वर्तते, किन्तु तत् शक्यं नास्ति। भूतले मनुष्यरूपेण यदि अस्माकम् अवतरणं जातं चेत् एका तु इच्छा अस्माकं मनसि भविष्यत्येव, किन्तु यदि सा इच्छा कर्तव्या वर्तते चेत् उत्तमा इच्छा कर्तव्या। एवं च सर्वोत्कृष्टा सर्वोत्तमा इच्छा वर्तते मोक्षेच्छा, मोक्षस्य इच्छा, मोक्षेच्छा। सा इच्छा कर्तव्या। कश्चित् कथयति, कलिकाले यदि कश्चित् कथयति अहं तु न स्वीकरोमि, यदि भवन्तः स्वीकुर्वन्ति चेत् कुर्वन्तु। यद् मनुष्यावतारे मनुष्यरूपेण तत्रापि कलियुगे मनसि एकापि इच्छा नास्ति, भवतु मोक्षस्य इच्छा नास्ति, किन्तु अन्या काचित् इच्छा नास्ति, एतादृशं न भवति। कदाचित् अस्माकं मनसि भावः भवति, मम पुत्रः वा मम सन्ततिः उत्तमप्रकारेण यदि अध्ययनं करोति, पठिष्यति, तस्य जीवनम् एकवारम् उत्कृष्टं भवेत्, सा एव इच्छा वर्तते, पश्चादन्या इच्छा नास्ति। किन्तु यदा सा इच्छा पूर्णा भवति चेत् अपरा इच्छा आगच्छति। मनुष्यस्य स्वभावः, कलियुगस्य प्रभावः। मनुष्यस्य स्वभावः, कलियुगस्य प्रभावः। आभ्यां द्वाभ्यां सर्वं भवति, स्वभाव प्रभावाभ्यां सर्वं भवति। तर्हि इच्छा तु कर्तव्या भवति, किन्तु शास्त्रं कथयति इच्छा कर्तव्या अस्ति चेत् मोक्षस्य इच्छा कर्तव्या। सा उत्कृष्टा इच्छा वर्तते। अतः भगवत्पादाः कथयन्ति यथा यथा वासना न्यूना भवति, स्वल्पा भवति, तथा तथा मनः अधिकं विक्षिप्तं न भवति। यत् भवद्भिः ध्यानेन द्रष्टव्यं, समाजे एकवारं साक्षिभावेन एतत् सर्वं द्रष्टव्यं। तेषां मनः एव विक्षिप्तं नास्ति यस्मिन् मनसि इच्छाः न सन्ति, वासनाः न सन्ति। यद् भवति तद् भवति। उत्तमा सहजावस्था, सहजावस्थायां यद् भवति तत् प्रेम्णा सहजतया स्वीक्रियते, भवति चेत् भवति। समुद्रे तरंगाः सन्ति चेत् सन्ति, नद्यः प्रवहन्ति प्रवहन्ति, खगाः उड्डयन्ति उड्डयन्ति।
वृक्षाः फलानि यच्छन्ति यच्छन्ति, मेघाः वर्षन्ति वर्षन्ति। तद्वत् साक्षिभावेन यत्किमपि भवति सहजाव, मया किमपि न क्रियते अपि तु भवति। क्रूधातोः प्राधान्यं नास्ति, भूधातोः प्राधान्यं वर्तते। यदि मनुष्यस्य जीवने भूधातोः प्राधान्यं भवति चेत् सर्वं भवति, किन्तु भूधातोः प्राधान्यम् एवमेव न भवति। तदर्थं सद्गुरोः कृपा परमावश्यकी वर्तते। दुर्लभो विषयत्यागः दुर्लभं तत्त्वदर्शनं दुर्लभा सहजावस्था सद्गुरोः करुणां विना। किन्तु सुलभो विषयत्यागः सुलभं तत्त्वदर्शनं सुलभा सहजावस्था सद्गुरोः करुणा यदि। यदि सद्गुरोः करुणा अस्ति चेत् उत्तमा सहजावस्था आगच्छति। पश्चात् यत्किमपि भवति साक्षिभावेन सर्वं विलोक्य अस्माकं कार्यम् अस्माकं दायित्वं वर्तते यद् मम मनः आत्मनि स्थिरं भवेत् तदेकमेव कार्यं मया कर्तव्यमस्ति। यदि आदीनं यदि वयं किमपि न कुर्मः चलिष्यति। यत्र यत्र मनः गच्छति तस्य तस्य पृष्ठे गन्तव्यं, केवलं द्रष्टव्यं मनः कुत्र गच्छति। मनसे न किमपि कथनीयम्, उपदेशः न देयः, मनसे केवलं द्रष्टव्यं। हे मनः, त्वं कुत्र गच्छसि, अहं त्वया सह आगच्छामि, भवतु मिलित्वा आवां गच्छावः। पश्चात् मनः विचारयति, ओ मम स्वामी तु मम पृष्ठे अस्ति, भवतु न ताडयति न मारयति न प्रेरयति न बोधयति न उपदिशति, केवलम् अस्माकं स्थितिः तेन सह भवति चेदपि कार्यं बहु सरलं सहजं भवति। अत्र भगवत्पादाः कथयन्ति, यथा यथा वासनाः न्यूनाः भविष्यन्ति तथा तथा मनसि विक्षेपाः न भविष्यन्ति। यथा यथा मनसि विक्षेपाः न सन्ति तथा तथा अस्माकं बुद्धिः मननशीला भविष्यति, चिन्तनशीला भविष्यति, चिन्तनपरायणा भविष्यति। पश्चात् बुद्धिः चिन्तनप्रवृत्तौ प्रवृत्ता भविष्यति। तेन कारणेन वासनाशून्यत्वम् आगमिष्यति, अस्माकं मनसि कश्चित् विक्षेपः न भविष्यति। एवं च निदिध्यासनस्य एका अवस्था स्वतः एव भविष्यति। तद् वातावरणं यदि अस्माभिः निर्मातव्यं वर्तते चेत् अनेन प्रकारेण, यथा यज्ञः भवति चेत् पर्जन्यस्य व्यवस्था आकाशमार्गे स्वतः भवति। अस्माकम् एकमेव दायित्वम्, अस्माभिः यज्ञः कर्तव्यः। यज्ञः अर्थात् तत् पवित्रं कार्यं, पवित्रं कर्म, पवित्रभावेन शुद्धभावेन अस्माभिः कर्तव्यं। शुद्धभावः प्रभौ स्थाप्यो न चातुर्यं प्रयोजकम् अंतर्यामि समस्तानां भावं जानाति मानसम्। एवं प्रकारेण शुद्धभावेन प्रेमपूर्वकं भावपूर्णेन चेतसा निष्ठया यदि क्रियते, यदि भवति सहजावस्थायां पर्याप्तं। पश्चात् आत्मनः दिव्यानुभूतिं कर्तुं शक्यते। अत्र भगवत्पादाः कथयन्ति, प्रतिबन्धशून्यत्वं, पश्चात् प्रतिबन्धत्वं न भवति, बन्धनं न भवति। वयं मुक्ताः, वयं स्वभावतः मुक्ताः। स्वयं परमात्मा श्रीमद्भागवत महापुराणे कथयति, वयं न बद्धाः, वयं तु मुक्ताः। अस्माकं स्वभावः बन्धने नास्ति, मुक्तौ वर्तते। तर्हि व्यवहारेण, सम्बन्धेन, समाजेन, कुटुम्बेन, परिवारेण यथा वयं मुक्ताः इति अस्माकं यदि दिव्यानुभूतिः वर्तते चेत् अयमेव अस्माकं स्वभावः। न केवलं हंसाः, परमहंसाः, ज्ञानिनः, विद्वांसः ते एव मुक्ताः, किन्तु ते मुक्तेः अनुभूतिं कुर्वन्ति। वयमपि मुक्ताः, किन्तु मुक्तेः अनुभूतिः न भवति। तदर्थम् अस्माभिः कश्चित् प्रामाणिकः प्रयासः कर्तव्यः भवति। यदि वयं प्रयासं कुर्मः, यदि वयम् अनुभूतिं कुर्मः, यदि वयं निष्ठया एतत् सर्वं विलोकयामः चेत् अस्माकं नेत्रयोः पुरस्तादेव सर्वं वर्तते। तदर्थं मया परलोकस्य यात्रा करणीया भविष्यति, तत्र गत्वा द्रष्टव्यं भविष्यति यदिदानीम् अहं मुक्तेः अनुभूतिं कर्तुं शक्नोमि वा न, मम प्रारब्धे मम भाग्ये एतत् लिखितमस्ति वा न, एतत् सर्वं न करणीयं भविष्यति, स्वतः सर्वं भविष्यति।
अतः अत्र भगवत्पादैः इदं प्रतिपादितं यथा यथा वासनाः न्यूनाः भवन्ति अर्थात् अस्माकम् इच्छानां क्षयः भवति, नाशः भवति। इच्छाः न क्रियन्ते, इच्छाः न भवन्ति, भवन्ति चेद् एका महत्त्वपूर्णा इच्छा भवति। आदौ अस्माभिः तदेव द्रष्टव्यं यद् एकस्मिन् दिवसे मम शरीरे, मम चेतसि, मम बुद्धौ 1,000 इच्छाः समुत्पन्नाः, तर्हि 1,000 इच्छानां नाशः एकस्मिन् दिवसे एव न भविष्यति। दिवसे अस्माभिः एका इच्छा न्यूना कर्तव्या। भवतु 99 अधिकं 900 इच्छाः भवन्ति, चिन्ता नास्ति, सः अपि उत्सवः। तृतीय दिवसे पुनः प्रयासः कर्तव्यः, इतोपि एका इच्छा न्यूना भवेत्। एवं प्रकारेण प्रतिदिनं यदि अस्माभिः एतस्याः यात्रायाः अनुभवः क्रियते चेत् एकः दिवसः तादृशः गच्छति यस्मिन् दिवसे अस्माकं चेतसि एका एव इच्छा भवति, मोक्षे इच्छा, अन्यत् किमपि नेच्छामि। यथा इन्द्रः आगच्छति कर्णभारे, एवं च कथयति, कर्णः कथयति किं वाजिसहस्रं ददामि, धेनुसहस्रं ददामि, सुवर्णं ददामि, विविधाः इच्छाः तत्र प्रतिपादिताः। किन्तु सः इन्द्रः कथयति न, कवचकुण्डले मम रुचिः वर्तते, एका एव इच्छा, कवचकुण्डले। तर्हि उत्तमः तत्र एकः प्रकारः दत्तः, एकम् उदाहरणं दत्तं यत् केवलं कवचकुण्डले तस्य स्पृहा वर्तते। अस्माकं तु कवचकुण्डले अपि वर्तते, गोषु, धेनुषु, वाजिषु, गजेषु, सुवर्णेषु, वित्तेषु सर्वत्र अस्माकं स्पृहा वर्तते। किन्तु सः इन्द्रः कथयति कवचं कुण्डलं च इच्छामि, एका एव इच्छा। तर्हि तद्वत् भवतु अस्माकं चेतसि एका एव इच्छा वर्तते, किन्तु तस्याः इच्छायाः अपि अस्माभिः उत्सवः करणीयः। किमर्थम्? एका एव अस्ति, बह्व्यः इच्छाः न सन्ति। एका इच्छा तु भवति, मनुष्यस्य स्वभावः, कालस्य प्रभावः, तस्य उत्सवः कर्तव्यः। इदमपि प्राप्तव्यम्, इदमपि प्राप्तव्यम्, इदमपि प्राप्तव्यं, तर्हि सर्वं मया संगृह्य स्थापनीयम् अस्ति, सर्वं मया संरक्षणीयम् अस्ति, कदापि भवितुं नार्हति। एका एव इच्छा वर्तते, अहं प्रकृतिं द्रष्टुम् इच्छामि। सा एका प्रबला इच्छा का अस्ति, तस्याः इच्छायाः अस्माभिः मूल्याङ्कनं कर्तव्यम्, अवलोकनं कर्तव्यम् इति अत्र भगवत्पादाः कथयन्ति। तर्हि एवं प्रकारेण अत्र वासनात्यागविधिः, इदं यत् प्रकरणमस्ति तत् पूर्णतां गच्छति। यदि निष्ठया अस्माभिः आत्मतत्त्वं विलोक्यते चेत् अस्माकं मनः तत्र स्थिरं भविष्यति, बाह्यवासनानां त्यागः भविष्यति इति भगवत्पादानां वचनं वर्तते। अस्तु, कालः सञ्जातः इति कृत्वा अयं जनः अत्रैव विरमति। एतस्मिन् प्रकरणे काचित् त्रुटिः वा काश्चन त्रुटयः सञ्जाताः सन्ति चेत् क्षन्तव्योऽयं जनः। द्वाभ्यां श्लोकाभ्यां सत्रमिदम् अस्माभिः परिसमाप्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांतिः शांतिः शांतिः। ओम।